नियतं कुरु कर्म त्वम् कर्म ज्यायो ह्यकर्मणः। शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। नियतं कुरु कर्म त्वं कर्म ज्यायः हि अकर्मणः। शरीरयात्रा अपि च ते न प्रसिद्ध्येत् अकर्मणः। नियतं कुरु कर्म त्वं। नियतं कुरु कर्म त्वं। कर्म ज्यायो ह्यकर्मणः। कर्म ज्यायो ह्यकर्मणः। शरीरयात्रापि च ते। शरीरयात्रापि च ते। न प्रसिद्ध्येद कर्मणः। न प्रसिद्ध्येद कर्मणः। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः। शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः। शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः। शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः।